मोह एव च तमस्येतानि जायन्ते निर्विद्ये कुर्वन्तः यदा सत्त्वे प्रवृत्ते प्रलये याति देहवृत् तदोत्तमविदां लोकान् अमलान्यभिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषायते तथा प्रलीनस्तमयि मूर्तयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु दुःखम् अज्ञानं तमसः फलम् सर्वं जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः जगन्निर्गुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारैः यदा दृष्टानुपश्यति गुणेभ्यश्च